सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम्। अस्य श्रीललितासहस्रनामस्तोत्रमाला मन्त्रस्य वशिन्यादिवाग्देवता ऋषयः, अनुष्टुप् छन्दः,